शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरतश्चार्तेषु विघ्नस्वराट् तेने ब्रह्मकृताय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्म प्रोञ्चित कैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमस्त्रवस्तु शिवदं तावत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते त्रकृतिभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरगो भुवि भावुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् यं प्रप्रचण्डमनुपेदमपेदकृत्यं द्वैपायनो विरककादर आजुगाव पुत्रेदि तन्मयतयोतरवोऽभिनेदु तं सर्वबोधहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीप्यतदधिष्ठितां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां मूगं करोति वाचालं पङ्गुं लक्ष्यते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्ये सवैः वेदे साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुर असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम भूतैर्महर्भिर्य इमा पुरो विभुर् निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशेष भगवान् भजांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तावत्रय विनाशाय श्रीकृष्णाय वयं नमः। अथ दशमोऽध्यायः श्रीशुक उवाच इन्द्रमेवं समादिश्य भगवान् विश्वभावनः पश्यतामनिमेषाणां तत्रैवान्तर्दधे हरिः तदाभियाचितो देवै ऋषिराधर्वणो महान् मोदमान उवाचेदं प्रहसन्निव भारत अभिवृन्दारकायूयं न जानीत शरीरिणां संस्थायां यस्त्वभिद्रोहो दुःसहश्चेतनापहकां जिजीविषूणां जीवानाम् आत्मा प्रेष्ठ इहे स्थितः क उत्सहे दत्तं दातुं भिक्षमाणाय वैष्णवे देवा ऊचुः किं नु तद्दुस्त्यजं ब्रह्मन् पुंसां भूतानुकम्बिनां भवद्विदानां महतां पुण्यश्लोकेट्यकर्मणां ननु स्वार्थपरो लोका न वेद परसङ्कटं यदि वेद न याचेद न दीयानाह यदीश्वरः ऋषिरुवाच धर्मं वश्रोदुकामेन यूयं मे प्रत्युदाहृताः एष वः प्रियमात्मानं त्यजन्तं सन्ध्यजाम्यहं यो ध्रुवेणात्मना नाथा न धर्मं न यशः पुमान् ईहेदभूतयतया सत्सोचस्तावरैरपि एतावानव्ययो धर्मः पुण्यश्लोकैरुपासितः यो भूतशोकहर्षाभ्याम् आत्मा शोचति हृष्यति अको दैन्यमको कष्टं पारख्यैक्षणभङ्गुरैः यन्नोपकुर्यादस्वार्थ्यैर्मर्त्यस्वज्ञातिविग्रहैः श्रीशुक उवाच एवं कृतव्यवसितो दद्यङ्गाधर्वणस्तदुं परे भवति ब्रह्मण्याम् आत्मानं सन्नयन् जगौ यदाक्षासु मनो बुद्धि तत्त्वदृग्ध्वत्सबन्धनः आस्थितः परमं योगं न देकं बुबुधे गतम् अदेन्द्रो व्रजमुद्यम्य निर्मितं विश्वकर्मणा मुने शुक्तिभिरुक्सिक्तो भगवत्तेजसान्वितः मृदो देवगणैः सर्वैः गजेन्द्रो पर्यशोभद स्तूयमानो मुनिगणैः त्रैलोक्यं हर्षयन्निव वृत्रमभ्यद्रवच्छेदुम् असुरानीकयूधपैः पर्यस्तमोजसा राजन् क्रुद्धो रुद्र इवान्तकं तदसुराणाम् असुरै रणः परमदारुणः त्रेधामुखे नर्मदायाम् अभवत् प्रथमे युगे रुद्रैव सुभिरादित्यै अश्विभ्यां पितृवह्निभिः मरुद्भिर्भुभिः साध्यैर्विश्वे देवमरुत्पतिं दृष्ट्वा व्रजत् वज्रधरं शक्रं रोजमानं स्वयाश्रया नामृष्यन्नः सुरा राजन् मृदे वृत्रपुरप्सराः नमुची शम्बरो नर्वा द्विमूर्धा ऋषभो बरः हयग्रीवः शङ्कुशिरा विप्रचित्तिरयो मुखः
पुलोमा वृषपर्वा च प्रहेतिर्हेतिरुत्कलकां दैतेया दानवा यक्ष रक्षांसि च सहस्रशः सुमालिमालि प्रमुखाः कार्तस्वरूपरिच्छिदाः प्रतिषिध्येन्द्रसानेनाग्रं मृत्योरभिदुरासदम् अभ्यर्दयन्न सम्भ्रान्ताः सिंहनादेन दुर्मदाः गदाभिपरिकैर्बाणैः प्रासमुद्गरतोमरैः शूलैः परश्वदैः खड्गैः शदग्निर्भिर्षुदुन्दुभिः सर्वतो वा किरन् शस्त्रैः च विबुदर्शभान् न ते दृश्यन्त संचन्नाका शरजालै समन्ददक पुङ्खानुपुङ्खपदितैर्ज्योतिषीवनवोखनैः न ते शास्त्रास्त्रवर्षौका ह्यासेदुसुरसैनिकान् छिन्नासिद्धपदे देवैर् खलु हस्तैः सहस्रदाम् अदक्षिणास्त्रशस्त्रौख्या गिरिशृङ्गद्रुमोपलैः अभ्यवर्षन् सुरबलिं चिच्छिद्दुस्तांशपूर्ववद् तानक्षदान् स्वस्तिमदो निशाम्य शस्त्रात्र पूगैरदवृद्रनादाः द्रुमैदृशद्भिर्विविधादृशृङ्गैः अवीक्षितांस्तत्र सुरीन्द्रदैनिकान् सर्वे प्रयास अभवन् विमोका कृदा देवगणेषु दैत्यैः कृष्णानुकूलेषु यदा महत्सु शूद्रैः प्रयुक्ता रुषदीरूक्षवाचकां ते स्वप्रयासं विततं निरीक्ष्य हराभक्ता हदयुद्धदर्पाका पलायनायाजिमुखे विसृज्य पदिं मनस्ते ददुरातरासाराः वृत्रोऽसुरां स्थाननुगान् मनस्वी प्रदावद प्रेक्ष्य बभाष एतत् पलायिदं प्रेक्ष्य बलं च न भग्नं भयेन तीव्रेण विहस्य वीरः कालोपपन्नां रुचिरां मनस्विना उवाच वाचं पुरुषप्रवीरः हे विप्रचित्ते नमुचे पुलोमन् मया नर्वन् शम्बरमे शृणुध्वं जातस्य मृत्युर्ध्रुव एष सर्वदा प्रतिक्रिया यस्य च न चेकक्लुप्ता लोकाय शच्चाद तदो यदि ह्यमुं को नाम मृत्युं न वृणीदयुक्तं द्वौ मदाभिह मृत्युदुरापौ यद्ब्रह्म संधारणयाजितासुः कलेबरं योगरदो विजह्यात् यदग्रणीर्वीरशये निवृत्तः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे इन्द्रवृत्रासुरयुद्धवर्णनं नाम दशमोऽध्यायः। श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द।